अङ्गारकशक्तिधरो लोहिताङ्गोधरासुतः कुमारो मङ्गलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशिनः विद्युत् प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्तवस्त्रो रक्तायतीक्ष्णः लोहितो रक्तवर्णश्च सर्वकर्मावरोधकः रक्तमाल्यधरो हेमकुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पतेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमा वंशो द्योतकरं पुत्रं लभते नात्र संशयः यो अर्चयेदह्निभौमस्य मङ्गलं बहुपुष्पकैः सर्वाह्नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अङ्गारकशिक्तिधरो लोहिताङ्गोधरासुतः कुमारो मङ्गलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशिनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्तवस्त्रो रक्तायतीक्ष्णः लोहितो रक्तवर्णश्च सर्वकर्मावरोधकः रक्तमायधरो हेमकुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमा वंशो द्योतकरं पुत्रं लभते नात्र संशयः यो अर्चयेदह्निभौमस्य मङ्गलं बहुपुष्पकैः सर्वाह्नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् गारकशक्तिधरो लोहिताङ्गोधरा सुतः कुमारो मङ्गलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशिनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्तवस्त्रो रक्ताय लोहितो रक्तवर्णश्च सर्वकर्मावरोधकः रक्तमायधरो हेमकुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमा वंशो द्योतकरं पुत्रं लभते नात्र संशयः यो अर्चयेदह्निभौमस्य मङ्गलं बहुपुष्पकैः सर्वाह्नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् अङ्गारकशिक्तिधरो लोहिताङ्गोधरा कुमारो मङ्गलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशिनः विद्युत्प्रभो व्रणकरः कामदो धनहृत्कुजः सामगानप्रियो रक्तवस्त्रो रक्ताय लोहितो रक्तवर्णश्च सर्वकर्मावरोधकः रक्तमायधरो हेमकुण्डलीग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दौर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमा वंशो द्योतकरं पुत्रं लभते नात्र संशयः यो अर्चयेदह्निभौमस्य मङ्गलं बहुपुष्पकैः सर्वाह्नश्यति पीडा च तस्य ग्रहकृता ध्रुवम् इति श्रीस्कान्दपुराणे श्री, श्री अङ्गारकस्तोत्रम्